ॐ सूर्यादिनवग्रहेभ्यो नमः। अथ श्रीनवग्रहस्तोत्रम्। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापगनं प्रणतोऽस्मि दिवाकरं। दधिशङ्कतुषाराभं क्षीरोदार्णवसम्भवम् नमामि शशिनं सोमं शम्भो मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणं पेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। हिमकुण्डमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहु प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यहम्। इति व्यासमुखो गीतं य पठेषु समाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलां तेषाम् आरोग्यः पुष्टिवर्धनम्। इति महर्षि व्यासः विरचितं नवग्रहस्तोत्रं सम्पूर्णम्।